Hare Krishna, everyone. So today we will learn further shlokas from Srimad Bhagavatam. We are in the fifth canto. We will start learning from 5.5.4. Repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Nunam Nunam Pramattaha Kurute Vikarma Yat Indriya Preetaye Yat Indriyate Aprunoti. Aprunoti It is not apnoti. Aprunoti. Na sadhu manye yataha atmanaha ayam asan api kleshadaha asa dehaha. लाइन बाय लाइन अच्छी तरह से दोहराना. नूनम प्रमथ कुरुते विकर्म यद इंद्रिय प्रीतया आप्नुनोति. न साधु मन्ये यत आत्मनोयम् असन्नपि क्लेशद आस देहः. दो लाइन. नूनम प्रमत्त कुरुते विकर्म यद इंद्रिय प्रीतय आप्नुनोति. न साधु मन्ये यत आत्मनोयम् असन्नपि क्लेशद आस देहः. पूरा श्लोक. नूनम प्रमत्त कुरुते विकर्म यद इंद्रिय प्रीतय आप्नुनोति. न साधु मन्ये यत आत्मनोयम् असन्नपि क्लेशद आस देहः. Translation. When a person considers sense gratification the aim of life, he certainly becomes mad after materialistic living and engages in all kinds of sinful activity. He does not know that due to his past misdeeds, he has already received a body which, although temporary, is the cause of his
misery. Actually, the living entity should not have taken on a material body, but he has been awarded the material body for sense gratification. Therefore, I think it not befitting an intelligent man to involve himself again in the activities of sense gratification by which he perpetually gets material bodies one after another. Beautiful shloka and shloka to contemplate. Line by line sitting it. Nunam pramatta kurute vikarma. Nunam pramatta kurute vikarma. Nunam pramatta kurute vikarma. Nunam pramatta pramatta vikarma. Yad indriya pritaya aprunoti. Yad indriya pritaya aprunoti. न साधु मन्ये यत आत्मनोऽयम् न साधु मन्ये यत आत्मनोऽयम् I once again plead that people take care because the recording is going on and nobody should be a cause of disturbance. Asannapi kleshada asadehah. Asannapi Asannapi kleshada asadehah. दो लाइन एक साथ. नूनं प्रमत्त कुरुते विकर्म यद इंद्रिय प्रीतय आपृणोति. नूनं प्रमत्त कुरुते विकर्म यद इंद्रिय प्रीतय आपृणोति. न साधु मन्ये यत आत्मनोऽयम् असन्नपि क्लेशद आसदेहः. न साधु मन्ये यत आत्मनोऽयम् असन्नपि क्लेशद आसदेहः. पूरा श्लोक. नूनं प्रमत्त कुरुते विकर्म यद इंद्रिय प्रीतय आपृणोति. न साधु मन्ये यत आत्मनोऽयम् असन्नपि क्लेशद आसदेहः. और एक बार.
नूनं प्रमत्तः कुरुते विकर्म यद् इन्द्रियप्रीतय आप्नुनोति न साधु मन्ये यत आत्मनोऽयम् असन्नपि क्लेशद आसदेहः नूनं प्रमत्तकुरुते कर्म इन्द्रियप्रीत्या इन्द्रियप्रीत्या प्रणोति साधु मन्योऽयं असदेह Let's move to the next verse. 5.5.5. All fives. Parabhavaha tavat तावत् abodha jataha yavat यावत् na jigyasate atmatatvam yavat kriyaha tavat idam manaha vai karma atmakam yena sarva bandhaha sharira bandhaha line by line. Parabhavas tavat abodha jataha yavanna jignasata atmatatvam yavat kriyas tavat idam mano vai karmatmakam yena sharira bandhaha दो लाइन पराभवस्तावत् अबोध जातः यावन्न जिज्ञासत आत्मतत्वम् यावत् क्रियास्तावत् इदं मनो वै कर्मात्मकं येन शरीरबन्धः पूरा श्लोक पराभवस्तावत् अबोध जातः यावन्न जिज्ञासत आत्मतत्वम् यावत् क्रियास्तावत् इदं मनो वै कर्मात्मकं येन शरीरबन्धः Another beautiful shloka to ponder about. As long as one does not inquire about the spiritual values of life, one is defeated and subject to miseries arising from ignorance. Be it sinful or pious, karma has its resultant actions.
If a person is engaged in any kind of karma, his mind is called karmatmaka, colored with fruitive activity. As long as the mind is impure, consciousness is unclear, and as long as one is observed in purative activities, he has to accept a material body. Line by line, tune singing. पराभवस्तावदबोधजातः पराभवस्तावदबोधजातः यावन्न जिज्ञासत आत्मतत्त्वम् यावन्न जिज्ञासत आत्मतत्त्वम् यावत् क्रियास्तावदिदं मनो वै यावत् क्रियास्तावदिदं मनो वै कर्मात्मकं येन शरीरबन्धः कर्मात्मकं येन शरीरबन्धः दो लाइन पराभवस्तावदबोधजातः यावन्न जिज्ञासत आत्मतत्त्वम् पराभवस्तावदबोधजातः यावन्न जिज्ञासत आत्मतत्त्वम् यावत् क्रियास्तावदिदं मनो वै कर्मात्मकं येन शरीरबन्धः यावत् क्रियास्तावदिदं मनो वै कर्मात्मकं येन शरीरबन्धः पूरा श्लोक पराभवस्तावदबोधजातः यावन्न जिज्ञासत आत्मतत्त्वम् यावत् क्रियास्तावत् इदं मनो वै कर्मात्मकं येन शरीरबन्धः One more time. पराभवस्तावदबोधजातः यावन्न जिज्ञासत आत्मतत्त्वम् यावत् क्रियास्तावदिदं मनो वै
कर्मात्मकं येन शरीरबन्धः तावतीदं मनो आत्मकं येन शरीरबन्धः शरीरबन्धः। Next verse 5.5.8 पुंसः स्त्रियाः मिथुनि भावम् मिथुनी एतम् अयोः मिथः हृदयग्रन्थिम् आहुः अतः गृह क्षेत्र स्तुत आप्त वित्तैः जनस्य मोहः अयम् अहम् मम इति पुंसस्त्रिया मिथुनी भावम् एतम् तयोर्मिथो हृदयग्रन्थिम् आहुः One more time. तयोर्मिथो हृदयग्रन्थिम् आहुः अतो गृहक्षेत्र सुताप्त वित्तैः जनस्य मोहोऽयम् अहं ममेति दो लाइन पुंसस्त्रिया मिथुनि भावम् एतम् तयोर्मिथो हृदय ग्रन्थिम् आहुः अतो गृहक्षेत्र सुताप्त वित्तैः जनस्य मोहोऽयम् अहं ममेति अतो ममेति बोलना है मामेति ओके पूरा श्लोक पुंसस्त्रिया मिथुनी भावम् एतम् तयोर्मिथो हृदय ग्रन्थिम् आहुः अतो गृहक्षेत्र सुताप्त वित्तैः जनस्य मोहोऽयम् अहं ममेति Another shloka to ponder.
The attraction between male and female is the basic principle of material existence. On the basis of this misconception, which ties together the hearts of the male and the female, one becomes attracted to his body, home, property, children, relatives, and wealth. In this way, one increases life illusions and thinks in terms of I and mine. ट्यून में सीखेंगे श्लोका लाइन बाय लाइन। माता जी पहला लाइन लिखा। पुंसस्त्रिया मिथुनि भावं ये तम् पुंसस्त्रिया मिथुनि भावमेतम् तयोर्मिथो हृदय ग्रन्थिम् आहुः तयोर्मिथो हृदय ग्रन्थिम् आहुः अतो गृहक्षेत्र सुताप्तवित्तैः अतो गृहक्षेत्र सुताप्तवित्तैः जनस्य मोहोऽयमहं ममेति जनस्य मोहोऽयमहं ममेति दो लाइन। पुंसस्त्रिया मिथुनि भावं ये तम् तयोर्मिथो हृदय ग्रन्थिम् आहुः पुंसस्त्रिया मिथुनि भावमेतम् तयोर्मिथो हृदय ग्रन्थिमाहुः अतो गृहक्षेत्र सुताप्तवित्तैः जनस्य मोहोऽयमहं ममेति अतो गृहक्षेत्र सुताप्तवित्तैः जनस्य मोहोऽयमहं ममेति पूरा श्लोक। पुंसस्त्रिया मिथुनि भावमेतम् तयोर्मिथो हृदय ग्रन्थिम् आहुः अतो गृहक्षेत्र सुताप्तवित्तैः जनस्य मोहोऽयमहं ममेति One more time.
पुंसस्त्रिया मिथुनि भावमेतं तयोर्मिथो हृदय ग्रन्थिमाहुः अतो गृहक्षेत्रसुताप्तवित्तैः जनस्य मोहोऽयमहं ममेति आज सीखा हुआ श्लोक रिवाइज करेंगे 3 श्लोक का। इसके पहले 5.5.4 नूनं प्रमत्तः कुरुते विकर्म यत् इन्द्रिय प्रीतय आप्नुनोति न साधु मन्ये यत आत्मनोऽयम् असन्नपि क्लेशद आसदेहः 5.5.5 पराभवस्तावदबोधजातः यावन्न जिज्ञासत आत्मतत्त्वं यावत् क्रियास्तावदिदं मनो वै कर्मात्मकं येन शरीरबन्धः 5.5.8 पुंसस्त्रिया मिथुनि भावमेतं तयोर्मिथो हृदय ग्रन्थिमाहुः अतो गृहक्षेत्रसुताप्तवित्तैः जनस्य मोहोऽयमहं ममेति। Repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Hare Rama, Hare Rama, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Rama Rama, Hare